प्रातस्मरामि करुणावरुणालयन्तं श्रीदत्तमार्तवरदं वरदण्डहस्तं सन्तं निजार्तिशमनं दमनं विनीता स्वान्तर्गताखिलमलं विमलं प्रशान्तम् प्रातर्भजामि भजदिष्टवरप्रदन्तं दत्तं प्रसादसदनं वरहीरदन्तं कान्तं मुदात्रितनयं भवमोक्षहेतुं सेतुं वृषस्य परमं जगदादिहेतुम् प्रातर्नमामि प्रयतो न सूया पुत्रं स्वमित्रं यमितो न सूया भूयां समाप्तास्तमिहार्तबन्धुं कारुण्यसिन्धुं प्रणमामि भक्त्या लोकत्रयय गुरोर्यस्तु श्लोकत्रयमिदं पठेत् श्रीदत्तात्रेयदेवस्य तस्य संसारभीकुतः दत्तं सनातनं ब्रह्म निर्विकारं निरञ्जनम् आदिदेवं निराकारं व्यक्तं गुणविवर्जितं यच्चिष्यस्मरणात् पद्यो गतनष्टादिलभ्यते ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तम् बालार्कप्रभमिन्द्रनीलजटिलं भस्माङ्गरागोज्ज्वलं शान्तं नादविलीनचित्तपवनं शार्दूलचर्माम्बरं ब्रह्मज्ञैः सनकादिभिः परिवृत्तं सिद्धैः समाराधितं दत्तात्रेयमुपास्महे हृदि मुदा ध्येयं सदा योगिभिः। ॐ श्री दत्तात्रेयाय नमः। ॐ श्री दत्तात्रेयाय नमः। ॐ श्री दत्तात्रेयाय नमः। ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पात्वा नसूये यश्चन्द्रमण्डलमध्यगः ऊर्चं मनोमयः पातु हं क्षं द्विदलपद्मभूः ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकश्रुती नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्टौ पातु धार्मिकः कपोलावत्रिभू पातु पात्वशेषं ममात्मवित् सर्वात्मा षोडशाराभ्य स्थितस्वात्मावताद्गलम् स्कन्दौ चन्द्रानुजः पातु भुजौ पातु कृतादिभूः यत्रुणी शत्रुजित् पातु पातु वक्षस्थलं हरिः काधितान्तद्वादशारा पद्मगो मरुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञः कुक्षी पातु कृपानिधिः डकाराधिपकारान्त
दशारसरसीरुहे नाभिस्थले वर्तमानो नाभिं वक्नोत्मकोऽवतु वह्नितत्त्वमयो योगी रक्षतान्मणिपूरकम् कटिं कटिस्थब्रह्माण्ड वासुदेवात्मकोऽवतु वकारादिलकारान्त षट्पत्राम्बुजबोधकः जलतत्त्वमयो योगी स्वादिष्टानां ममावतु सिद्धासनसमासीन ऊरु सिद्धेश्वरोऽवतु वादिशान्तचत्पुष्पत्र सरोरुहनिबोधकः मालाधारं महीरूपो रक्षताद्वीर्यनिग्रही मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रही पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पात्ववधूतेन्द्र पात्वङ्घ्रितीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशव चर्मं चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जां मज्जात्मकोऽवतु अस्तिनी स्थिरदीपायेन्मेधां वेदा प्रपालयेत् शुक्रं सुखकरं पातु चित्तं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातीशः पातु ज्ञानेन्द्रियाण्यजः बन्धून् बन्धुत्वमहपाय शत्रुभ्यः पातु शत्रुजित् गृहारामधनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्यां प्रकृतिवित् पातु पश्वादीन् पातु चारङ्गभृत् प्राणान् पातु प्रधानज्ञो भक्ष्यादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पात्वाग्नेयं मखात्मकः यां यां धर्मात्मकः पातु नैऋत्यां सर्ववैरिहृत् वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कौबेर्यां दनदः पातु पात्वैशान्यं महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वदस्ताज्जगतातरः रक्षहीनां तु यत्स्थानं रक्षत्वादिमुनीश्वरः ऊर्ध्वं पातु महासिद्धः पात्वदस्ताज्जटाधरः रक्षाहीनं तु यत्स्थानं रक्षत्वादिमुनीश्वरः अथ मूलमन्त्रः अथ मालामन्त्रः अथ करन्यास हृदयादिन्यासः ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय
सर्वकामफलप्रदाय ॐ भवबन्धमोचनाय ह्रीं सकलविभूतिदाय ह्रूं साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयाय वशीकरणाय सौः सर्वमनक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां महाचिरञ्जीविने वषट् वशीकुरु औषट् आकर्षय हुं विद्वेषय पट् उच्चाटय ठः स्तम्भय हें मारय नमः सम्पन्नाय स्वाहा पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि ग्रहान् निवारय व्याधिं निवारय दुःखं हर दारिद्र्यं विद्रावय देहं पोषय चित्तं तोषय सर्वमन्त्र सर्वयन्त्र सर्वतन्त्र सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धिदाय स्वाहा ॐ नमो महासिद्धिदाय स्वाहा एत्मने वज्रकवचं यः पठेत् शृणुयादपि वज्रकाय चिरञ्जीवी दत्तात्रेयोऽहमब्रुवम् अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् चन्दः श्रीदत्तात्रेय प्रीत्यर्थे नामपरायणे विनियोगः ॐ द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै लमित्यादिपञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तोदान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः
अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वताङ्गो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः निष्कलङ्को निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराणपुरुषो नघः अपारमहिमानन्तो ह्याद्यन्तरहिताकृतिः संसारवनदावग्नि भवसागरतारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्ता यत्रयनिवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नामरूपक्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षणसम्पूर्ण सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहारः सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्धविमोचनः विश्वम्भरो विश्वनाथो जगन्नाथो जगत्प्रभुः नित्यं पठति यो भक्त्या सर्वपापैः प्रमुच्यते सर्वदुःखप्रशमनौ सर्वारिष्टनिवारणौ भोगमोक्षप्रदौ नॄणां दत्तसायुज्यदायकौ पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् बालार्कप्रभमिन्द्रनीलजटिलं भस्माङ्गरागोज्ज्वलम् शान्तं नादविलीनचित्तपवनं शार्दूलचर्माम्बरम् ब्रह्मज्ञैः सनकादिभिः परिवृतं सिद्धैः समाराधितम् आत्रेयं समुपास्महे हृदि मुदा ध्येयं सदा योगिभिः दत्तात्रेयं शिवं शान्तं सच्चिदानन्दमद्वयम् आत्मरूपं वरं दिव्यम् अवधूतमुपास्महे कृते जनार्दनो देवः त्रेतायां रघुनन्दनः द्वापरे रामकृष्णौ च कलौ श्रीपादवल्लभः औदुम्बरः कल्पवृक्षः कामधेनुश्च सङ्गमः चिन्तामणिः गुरुपादः दुर्लभो भुवनत्रये मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले डमरुत्रिशूले यस्यस्त ऊर्ध्वकरयो शुभशङ्खचक्रे वन्दे तमत्रिवरदौ भुजशर्कयुक्तम्
आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमीड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं ज्ञानं तस्मै श्रीगुरवे नमः। शृणुवेदः वचो भूयः प्रीयसे त्वं यतोऽत्र वै शम्भुना कथितं देव्यै पार्वत्यै जपकारणात्। नाममन्त्रास्त्वया जप्या भक्तिमत्या सदाङ्गने वरदः कार्तवीर्यादि राजराज्यप्रदो नघः। विश्वश्लाघ्यो मिताचारो दत्तात्रेयो मुनीश्वरः पराशक्तिपदाश्लिष्टो योगानन्दसदोन्मदः। समस्तवैरितेजोहृत् परमामृतसागरः अनसूयागर्भरत्नं भोगमोक्षसुखप्रदः। नामान्येतानि देवस्य चतुर्दश जगद्गुरोः हरेर्दत्ताभिधानस्य जप्तव्यानि दिने दिने। अनन्तसंसारसमुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। कवित्ववारासि निशाकराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्याः मूकाच्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। नालीकनीकाशपदकृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। नृपालिमौलिव्रजरत्नकान्ति सरिद्विराजयशकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां। पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां याड्याब्धिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवाङ्घ्रिस्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां।
स्वार्चापराणमखिलेष्टदाभ्यां स्वाहा सहायाक्षधुरन्धराभ्याम् स्वान्ताच्च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् मूलाधारे वारिजपत्रे चतुरस्रं वं शं शं सं वर्णविशालैः सुविशालैः रक्तं वर्णौ श्रीगणनाथं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि स्वादिष्टाने षड्दलचक्रे तनुलिङ्गे बालां तावत् वर्णविशालैः सुविशालैः पीतं वर्णं वाक्पतिरूपं द्रुहिणन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि नाभौ स्थाने पत्रदशाब्दे वर्णे नीलं वर्णं निर्गुणरूपं निगमाद्यम् लक्ष्मीकान्तं गरुडारूढं नरवीरं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि हृत्पद्मान्ते द्वादशपत्रे कठवर्णे शम्भोशेषं जीवविशेषं स्मरयन्तम् सृष्टिस्थित्यन्तौ कुर्वन्तौ शिवशक्त्यो दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि कण्ठस्थाने पत्रविशुद्धे कमलान्ते चन्द्राकारे षोडशपत्रे स्वरवर्णे मायाधीशं जीवविशेषं निजमूर्तिं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि आज्ञाचक्रे भ्रुकुटिस्थाने त्रिदलान्ते हं क्षं बीजं ज्ञानमयं तं गुरुमूर्तिं विद्युद्वर्णौ नन्दमयं तं निटिलाक्षं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि नित्यानन्दं ब्रह्ममुकुन्दं भगवन्तं ब्रह्मज्ञानं सत्यमनन्तं भवरूपं ब्रह्मापर्णौ
नन्दमयौतं गुरुमूर्तिं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि शान्ताकारे शेषशयनां सुरवन्द्यं कान्तानाथं कोमलगात्रं कमलाक्षं चिन्तारत्नं चिद्घनरूपं द्विजराजौ दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। महादेव महादेव देवदेव महेश्वरा देवदेवस्तवं दिव्यं श्रोतुमिच्छाम्यहं प्रभो दत्तस्य वद माहात्म्यं देवदेवदयानिधे दत्तात् परतरं नास्ति पुरा व्यासेन कीर्तितं जगद्गुरु जगन्नाथो गीयते नारदादिभिः तत्सर्वं ब्रूहि मे देव करुणाकर शङ्कर शृणु दिव्यं व्यासपुत्र गुह्याद्गुह्यतरं महत् यस्य स्मरणमात्रेण मुच्यते सर्वबन्धनात् दत्तं सनातनं ब्रह्म निर्विकारं निरञ्जनम् आदिदेवं निराकारं व्यक्तं गुणविवर्जितं नामरूपक्रियातीतं निस्सङ्गं देववन्दितं नारायणं शिवं शुद्धं दृश्यदर्शनवन्दितं परेशं पार्वतीकान्तं रमाधीशं दिगम्बरं निर्मलो नित्यतृप्तात्मा नित्यानन्दो महेश्वरः ब्रह्मा विष्णुः शिवः साक्षात् गोविन्दो गतिदायकः पीताम्बरधरो देवो माधवः सुरसेवितः मृत्युञ्जयो महारुद्रकार्तवीर्यवरप्रदः ओमित्येकाक्षरं बीजं क्षराक्षरपदं हरं गया काशी कुरुक्षेत्रं प्रयागं बदर्याश्रमम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयं गौतमी जाह्नवी भीमा गण्डकी च सरस्वती एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयं सरयू तुङ्गभद्रा च यमुना जलवाहिनी एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयं ताम्रपर्णी प्रणीता च गोमती तापनाशिनी एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयं नर्मदा सिन्धु कावेरी कृष्णवेणी तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अवन्ती द्वारकामाया मल्लिनाथस्य दर्शनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अयोध्या मधुरा काञ्ची रेणुका सेतुबन्धनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् द्वादश ज्योतिर्लिङ्गानि वाराहे पुष्करे तथा एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम्
ज्वालामुखी हिङ्गूला च सप्रशृङ्गा तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अहोबिलं त्रिपदङ्गां गङ्गासागरमेव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् करवीरं महास्थानं रङ्गनाथस्तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् शाकम्भरी च मूकाम्बा कार्तिकस्वामिदर्शनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् एकादशी व्रतं चैव अष्टाङ्गं योगसाधनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् व्रतं निष्ठा तपोदानं सामगानं तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् मुक्तिक्षेत्रं च कामाक्षी तुलजा सिद्धदेवता एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अन्नहोमादिकं दानं मेदिन्याश्च गजो वृषः एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् माघकार्तिकयोः स्नानं सन्न्यासं ब्रह्मचर्यकम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अमितं पोषणं पुण्यमुपकारं तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् जगन्नाथं च गोकर्णं पाण्डुरङ्गं तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् सर्वदेव नमस्कारः सर्वयज्ञाः प्रकीर्तिताः एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् षट्शास्त्राणि पुराणानि अष्टव्याकरणानि च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् सावित्रीं प्रणवं जप्त्या चतुर्वेदांश्च पारगा एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् कन्यदानानि पुण्यानि वानप्रस्थस्य पोषणम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् वापीकूपतटाकानि काननारोहाणीनि च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वत्थं तुलसीं धात्रीं सेवते यो नरः सदा एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् शिवं विष्णुं गणेशं च शक्तिं सूर्यं च पूजनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् गोहत्यादिसहस्राणि ब्रह्महत्यास्तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् स्वर्णस्तेयं सुरापानं मातुर्गमनकल्बिषम् मुच्यते सर्वपापेभ्यो दत्त इत्यक्षरद्वयम् स्त्रीहत्यादिकृतं पापं बालहत्या सदैव च मुच्यते सर्वपापेभ्यो दत्त इत्यक्षरद्वयम् प्रायश्चित्तं कृतं तेन
सर्वपापप्रणाशनं ब्रह्मत्वं लभते ज्ञानं दत्त इत्यक्षरद्वयम् कलिदोषविनाशार्थं जपेदेकाग्रमानसः श्रीगुरुं परमानन्दं दत्त इत्यक्षरद्वयम् दत्त दत्त इदं वाक्यं तारकं सर्वदेहिनां श्रद्धयुक्तो जपे नित्यं दत्त इत्यक्षरद्वयम् केशवं माधवं विष्णुं गोविन्दं गोपतिं हरिं गुरूणां पठ्यते विद्यानेतत्सर्वं शुभावहम् निरञ्जनं निराकारं देवदेवं जनार्दनं मायायुक्तजपे नित्यं पावनं सर्वदेहिनाम् आदिनाथं सुरश्रेष्ठं कृष्णं श्यामं जगद्गुरुं सिद्धराजं गुणातीतं रामं राजीवलोचनं नारायणं परब्रह्म लक्ष्मीकान्तं परात्परम् अप्रमेयं सुरानन्दं नमो दत्तं दिगम्बरं योगिराजो त्रिवरदः सुराध्यक्षो गुणान्तकः अनसूयात्मजो देवो देवतागतिदायकः गोपनीयः प्रयत्नेन अयं सुरमुनीश्वरैः समस्तऋषिभिः सर्वैः भक्त्या स्तुत्या महात्मभिः नारदेन सुरेन्द्रेण सनकादैर्म्यहात्मभिः गौतमेन च गर्गेण व्यासेन कपिलेन च वासुदेवेन दक्षेण अत्रिभार्गवमुद्गलैः वसिष्ठप्रमुखैः सर्वैर्गीयते सर्वमादरात् विनायकेन रुद्रेण स्वामिना कार्तिकेन च मार्कण्डेयेन दौम्येन कीर्तितं स्तवमुत्तमम् मरीच्या मुनीन्द्रैश्च शुककर्दमसत्तमैः अङ्गिराकृतपौलस्त्य भृगुकश्यपजैमिनिः गुरोस्तवमधीयानो विजयी सर्वदा भवेत् गुरुसायुज्यमाप्नोति गुरुनाम पठेद्बुधः गुरो परतरं नास्ति सत्यं सत्यं न संशयः गुरोपादोदकं पीत्वा गुरोर्नाम सदा जपेत् तेऽपि सन्न्यासिनो ज्ञाय इतरे वेषधारिणः गङ्गाद्याः सरितः सर्वा गुरुपादाम्बुजं सदा गुरुस्तवं न जानाति गुरुनाममुखेन हि पशुतुल्यं निजानीयात् सत्यं सत्यं महामुने इदं स्तोत्रं महद्दिव्यं स्तवराजं मनोहरम् पठनाश्रवणाध्यानात् सर्वान् कामनवाप्नुयात् वेदान्तवेद्यं वरयोगिरूपं जगत्प्रकाशं सुरलोकपूज्यम् इष्टार्थसिद्धिं करुणाकरेशं श्रीपादराजं शरणं प्रपद्ये योगीशरूपं परमात्मवेशम् सदानुरागं सहकार्यरूपम् वरप्रसादं विबुधैकसेव्यं श्रीपादराजं शरणं प्रपद्ये काषायवस्त्रं करदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खम् चक्रं गदाभूषितभूषणाढ्यं श्रीपादराजं शरणं प्रपद्ये
భూలోకసారం భువనైకనాథం నాదాదినాథం నరలోకనాథం కృష్ణావతారం కరుణాకటాక్షం శ్రీపాదరాజం శరణం ప్రపద్యే లోకాభిరామం గుణభూషణాఢ్యం తేజోమునిశ్రేష్టమునివరేణ్యం సమస్తదుఃఖాని వినాశయంతం శ్రీపాదరాజం శరణం ప్రపద్యే కృష్ణాసుతీరే వసతే ప్రసిద్ధం శ్రీపాదశ్రీవల్లభయోగిమూర్తిం సర్వే జనైశ్చింతితకల్పవృక్షం శ్రీపాదరాజం శరణం ప్రపద్యే మంత్రాభిరాజం యతిరాజపూజ్యం త్రైలోక్యనాథం జనసేవ్యనాథం ఆనందచిత్తం అఖిలాత్మతేజం శ్రీపాదరాజం శరణం ప్రపద్యే మంత్రానుగమ్యం మహానిర్మితేజం మహాత్ప్రకాశం మహాశాంతమూర్తిం త్రైలోక్యచిత్తం అఖిలాత్మతేజం శ్రీపాదరాజం శరణం ప్రపద్యే శ్రీపాదాష్టకం ఇదం పుణ్యం ప్రాతురుద్ధాయ యః పఠేత్ కోటిజన్మ కృతం పాపం స్మరణేన వినశ్యతి